न भवति। अस्तु अस्तु तर्हि आरम्भं कुर्मः। यथा अस्माभिः ज्ञायते अद्य शनिवासरः अस्ति, अस्माकं प्रेजेण्टेशन् दिवसः अस्ति। अद्य प्रेजेण्टेशन् द्वयम् अस्माभिः द्रक्ष्यते। सरोजभ्रातुः अस्ति, पुनः एतत् सागरभ्रातुः अद्य प्रेजेण्टेशन् वर्तते। पूर्वम् अजन्तस्त्रीलिङ्गप्रकरणस्य अन्ते केचन शब्दाः निर्दिष्टाः आसन् सर्वेषां कृते। तत्र यः शब्दः यस्य कृते निर्दिष्टः तस्य शब्दस्य अद्य प्रेजेण्टेशन् वर्तते। अतः वयम् आदौ सरोजभ्रातुः प्रेजेण्टेशन् स्वीकुर्मः। सरोजभ्रात्रा आदौ स्वीयं परिचयं वक्तव्यं, ततः परं कः शब्दः प्रेजेण्ट् क्रियते सः वक्तव्यः, ततः परम् आरम्भः करणीयः। अस्तु, अहम् इदं प्रेजेण्ट् करोमि। सरोजभ्राता सज्जः अस्ति खलु? एतत् दृश्यते खलु? पत्रसङ्ख्या अत्र अस्ति। आम्, इतः एव अस्ति खलु? आम् महोदय। एतत् दृश्यते? आम्, कर्तुं शक्नुवन्ति इदानीं। वदन्तु। करोमि वा? आम्, कुर्वन्तु। मम नाम सर्वस्नाथ मिश्रः। अहं राष्ट्रीय संस्कृत संस्थान श्री सदाशिव परिसर पुरीयाम् अहम् अजन्तस्त्रीलिङ्गस्य ऋकारान्त शब्दस्य मातृशब्दस्य रूपसिद्धिं करोमि। आदौ मातृयुक्तसु अर्थवत्तादिकं कृत्यधिकसमासस्य इति सूत्रेण प्रातिपदिकसंज्ञायां प्रत्ययपरस्य ज्ञानप्रातिपदिकात् एति एतेषां सूत्रेण अधिकारः अस्ति। पुनश्च स्वोजस् अमूर्षस् इति सूत्रेण सुप्रत्ययः आगच्छति। मातृयुक्तसु इति जाते ऋतोगि सर्वनामस्थानयोः इति सूत्रेण गुणप्राप्ते तं प्रबाध्य ऋदुसनस्पुरोदंसो अनिहताञ्च इति सूत्रेण अनङ्गादेशः भवति। पुनः अनुबन्धलोपः भवति। वर्णसम्मेलने मातन् युक्त स इति जाते सर्वनाम स्थाने चासंबद्धो इति सूत्रेण नान्तस्य स्थाने दीर्घकार्यं भवति। अर्थात् मातान् युक्त स इति जाते हलोज्ञाभ्यो दीर्घः सुप्तिस्य उत्तम हल इति सूत्रेण हकारस्य लोपः भवति। न लोपो प्रातिपदिकान्तस्य इति सूत्रेण नकारस्य लोपे माता इति रूपं सिद्धम्। माता प्रथमा द्विवचने मातृयुक्त औ प्रातिपदिक संज्ञा स्वादिकार्ये मातृयुक्त औ इति जाते ऋतोगि सर्वनाम स्थानयोः इति सूत्रेण ऋकारस्य स्थाने गुणकार्ये उरन् रपरः इति सूत्रेण रपरत्वे अरादेशे मात युक्त और औ इति जाते पुनः परस्पर वर्ण संयोगे मातरौ इति रूपं सिद्धम्। प्रथमा बहुवचने प्रातिपदिक संज्ञायां आदिकार्ये अनुबंध लोपे मातृयुक्त अस् इति जाते ऋकारस्य ऋतोगि सर्वनाम स्थानयोः इति सूत्रेण ऋकारस्य गुणे मातयुक्त उरन् रपरः इति सूत्रेण रपरत्वे अरादेशे मातयुक्त और युक्त अस् इति जाते पुनः परस्पर वर्ण संयोगे मातरस् इति जाते पुनः तसोस्सरु ऋत्व विसर्गे च मातरः इति रूपं सिद्धम्।
किञ्चित् उपरि आमां द्वितीय द्विवचने मातृ मातृशब्दः प्रातिपदिक संज्ञा स्वादिकार्ये मातृशब्द अम् प्रत्ययः अमि पूर्वः इति सूत्रेण पूर्वरूप प्राप्ते तं प्रबाध्य ऋतोज्ञ सर्वनाम स्थानयोः इधर सूत्रेण इधर इधर बच्चे कर्ज लगा दो नया वाला लैपटॉप पुरन रपरः इति सूत्रेण रपरत्वे परस्पर वर्ण संयोगे मातरम इति रूपं सिद्धम् द्वितीय विभक्तौ एकवचनं द्वितीय विभक्तौ द्विवचने मातृशब्द अस्ति औट् प्रत्ययः अस्ति प्रातिपदिक संज्ञा विभक्ति कार्यम् अस्ति अनुबन्धलोपे मातृयुक्त औ इति जाते ऋतोङ्गी सर्वनाम स्थानयोः इति सूत्रेण गुणे पुरन रपर इति सूत्रेण रपरत्वे और आदेशे मात युक्त और उप इति जाते परस्पर वर्ण संयोगे मातरौ इति रूपं सिद्धम् द्वितीय बहुवचने प्रातिपदिक संज्ञा स्वादिकार्ये मातृ युक्त सस् इति जाते अनुबंध रूपे मात मात युक्त अस् इति जाते प्रथमयोः पूर्व सवर्णः इति सूत्रेण पूर्व सवर्ण दीर्घ प्राप्ते मातृ मातृ अस् वर्ण संयोग भवति मातृस् इति जाते ऋत्व विसर्गे च मातृः इति रूपं सिद्धम् तृतीय बहुवचने तृतीय एकवचने मातृ मातृ शब्दस्य तृतीय एकवचने प्रातिपदिक संज्ञा स्वादिकार्ये मातृयुक्तटा अनुबंध लोपे मातृयुक्त आ इको इति सूत्रेण ऋकारस्य स्थाने ऋकारादेशे मातृयुक्त र युक्त आ इति जाते परस्पर वर्ण संयोगे मात्रा इति रूपं सिद्धम् तृतीय द्विवचने मातृशब्द भ्यां प्रत्यय परस्पर वर्ण सम्मिलने मातृभ्यां तृतीय बहुवचने मातृशब्द अस्ति भिस् प्रत्यय अस्ति वर्ण सम्मिलने मातृभिस् ऋत्व विसर्गे च मातृभिः चतुर्थी एक वचने प्रातिपदिक संज्ञा स्वादिकार्ये मातृयुक्त के अनुबंध लोपे मातृयुक्त ए इको इति सूत्रेण यण कार्ये मातृयुक्त र युक्त ए परस्पर वर्ण संयोगे मात्रे इति रूपं सिद्धम् चतुर्थी द्विवचने मातृयुक्त भ्यां वर्ण सम्मेलने मातृभ्यां चतुर्थी बहुवचने मातृयुक्त अभ्यास वर्ण सम्मेलने मातृभ्यास ऋत्व विसर्गे मातृभ्यः पंचमी एकवचने मातृ शब्दस्य पंचमी एकवचने प्रातिपदिक संज्ञा स्वादिकार्ये अनुबंध लोपे मातृयुक्त अस् इति जाते ऋतौ इति सूत्रेण उकारादेशे प्राप्ते पुरन रपर इति सूत्रेण रपरत्वे मात उर् अस् इति जाते ततः परं वर्ण सम्मिलनं भवति मातुरस् इति भवति हलोङ्ग्या में दीर्घ सुप्तिस्य प्रयुक्तं हलि सूत्रेण सकारस्य लोपः प्राप्ते किन्तु तं प्रबाध्य रात्सस्य इति सूत्रेण संयोगान्तस्य सकारस्य लोपः भवति ततः परं मातर इति जाते विराम अवसानम् इति सूत्रेण अवसान संज्ञायां खरोवसानो विसर्जनीयः इति सूत्रेण रकारस्य विसर्गादेशे मातुः इति रूपं सिद्धं भवति पुनः पंचमी द्विवचने मातृभ्यां मातृशब्दभ्यां प्रत्यय मातृभ्यां वर्ण सम्मेलने पंचमी बहुवचने मातृशब्द भिस् प्रत्यय मातृभिस् ऋत्व विसर्गे च मातृभिः षष्ठी एकवचने मातृगंस् प्रातिपदिक संज्ञा स्वादिकार्ये अनुबंध लोपे मातृ अस् इति जाते पूर्वरूप एकादेशे मातृ पूर्ववत् एव चलति तस्य प्रक्रिया
पूर्ववत् मातुः इति रूपं सिद्धं भवति। पुनः षष्ठी द्विवचने मातृशब्दः अस्ति, उस् प्रत्ययः अस्ति, प्रातिपदिकसंज्ञा स्वादिकार्ये मा स्वादिकार्ये मातृयुक्तो उस् इति जाते। पुनः इको णचित् सूत्रेण ऋकारस्य स्थाने रकारादेशे मातर उस् इति जाते। पुनः वर्णसम्मेलने मात्रोः इति रूपं सिद्धम्। पुनः किं भवति मातर उस् इति जाते मातरोस् इति जाते तसोसरु ऋत्वे विसर्गे च मातृभूः इति रूपं सिद्धम्। आम् षष्ठी बहुवचने मातृयुक्त आम् प्रातिपदिकसंज्ञा स्वादिकार्य ह्रस्व अध्यापनोट् इति सूत्रेण अनुरागमे अनुबन्धलोपे मातॄणाम् इति जाते। पुनः नामी इति सूत्रेण अजन्तङ्गस्य दीर्घे मातॄणाम्। पुनः एकं वार्तिकम् आगच्छति रुवर्णस्य नस्य णत्वं वाच्यम् इति सूत्रेण नकारस्य णकारादेशे मातॄणाम् इति रूपं सिद्धम्। सप्तमी एकवचने मातृ शब्दः अस्ति, गि प्रत्ययः अस्ति, मातृ प्रातिपदिकसंज्ञा स्वादिकार्ये अनुबन्धलोपे मातृयुक्त इ इति जाते ऋतोगी सर्वनाम स्थानयोः इति सूत्रेण ऋकारस्य गृणे उरण्रपरः इति सूत्रेण रपरत्वे मात् और ची इति जाते परस्पर वर्ण संयोगे मातरि इति रूपं सिद्धम्। सप्तमी द्विवचने मातृ शब्दः अस्ति, ओस् प्रत्ययः अस्ति, षष्ठी विभक्ति द्विवचनवत् इत्यस्य रूपः भवति, इत्यस्य रूपः मात्रोः इति रूपं भवति। सप्तमी बहुवचने मातृ शब्दः अस्ति, ओस् प्रत्ययः अस्ति, मातृ सप्तमी बहुवचने मातृ शब्दः अस्ति, स्तु प्रत्ययः अस्ति, प्रातिपदिकसंज्ञा स्वादिकार्ये अनुबन्धलोके लोपे मातृयुक्त सु इति आगच्छति आदेश प्रत्ययोः इति सूत्रेण तालव्य दन्त सकारस्य मूर्धन्य सकारादेशे मातृषु इति रूपं सिद्धं भवति। संबोधन एकवचने मातृ शब्दः अस्ति, सुप्रत्ययः अस्ति, हे मातृसु एकवचनं सम्बन्धि इति सूत्रेण सम्बन्धि संज्ञायां ऋतोङ्गी सर्वनाम स्थान इति सूत्रेण गुणे रपरत्वे पुरण्डपर सूत्रेण रपरत्वे मातर्युक्त स इति जाते हलुज्ञा विसर्ग सप्तस्य प्रत्यं हल् इति सूत्रेण सकारस्य लोपे विराम अवसानं सूत्रेण अवसान संज्ञायां खरोवसान विसर्जनीय इति सूत्रेण रकारस्य विसर्गादेशे हे मातः इति रूपं सिद्धम्। संबोधन प्रथमा द्विवचने हे मातरौ प्रथमा पदेव चलति। संबोधनस्य प्रथमा बहुवचने हे मातरः इति रूपं सिद्धं भवति प्रथमा बहुवचनवत्। अस्तु, धन्यवादः। धन्यवादः सरोज जी, बहु उत्तमतया एतत् कृतं, साधितं च शब्दरूपम्। अत्र भवद्भिः सर्वैः अपि एतत् दृष्टं। कश्चन परिष्कारः अस्ति चेत् वक्तुं शक्नुवन्ति? कश्चन परिष्कारांशः वक्तव्यः वा? भवद्भिः सर्वैः अपि श्रुतं। कश्चन परिष्कारः करणीयः अत्र इत्युक्ते यद् यद् उक्तं सूत्रस्य इत्युक्ते प्रवृत्तिः भवति, पुनः एवं एवं रूपनिष्पत्तिः भवति, तत्र कश्चन परिष्कारः दृष्टः? गदाधर जी। आं महोदय, स्पष्टतया सम्यक् कृतमस्ति। आम्, कश्चन परिष्कारः अस्ति? आं, तेषां सूत्राणामपि उल्लेखः करणीयः, येषाम् अनिवार्यता वर्तते, यथा अस्माकं प्रत्ययः परश्च इति सर्वेषाम् इतोपि सोढुजस् इति तत् आदौ कृतम् आसीत्, सम्यक् अस्ति। आसीत्। हा, मया एतत् अत्र परिष्कारत्रयम् अवलोकितम् अस्ति, तत् अवधेयं किञ्चित् अस्माभिः। इत्युक्ते प्रथम एकवचने यथा उक्तं मातन् इति भवति, पुनः नान्तस्य दीर्घः भवति इति उक्तं खलु।
तत्र वक्तव्यं नान्तस्य उपधायाः दीर्घः भवति। सम्यक् अस्ति सरोज्जी? आम् महोदय। अस्तु, पुनः एकं स्थलम् एतदस्ति मातरस् इति। मातरस् इति यथा भवति, पुनः अत्र रात्सस्य इत्यस्य प्रवृत्तिः अस्ति। सम्यक्? भवता अत्र हलन्याभ्यो इत्यस्य उल्लेखः कृतः, तस्य प्राप्तिः अस्ति वा? मातरस्, मातरस् इति अस्ति। एकवारं पश्यन्तु परिस्थितिम्। एतत् फलकं दृश्यते खलु? मातरस्। अत्र हलन्याभ्यो इत्यस्य प्राप्तिः अस्ति? महोदय प्राप्तिः एव नास्ति। नास्ति खलु, अतः तस्य उल्लेखः न करणीयः। सम्यक्? आम् महोदय। यत्र प्राप्तिः अस्ति तत्रैव बाधः भविष्यति। सम्यक् अस्ति? अतः अयम् अंशः। पुनः एकः अंशः सप्तमी बहुवचने, इत्युक्ते तत्र सकारस्य षकारादेशः एवं किमपि उक्तमासीत्। यदि तत्र एवं वदामः आदेशप्रत्यययोः इत्यनेन प्रत्ययावयवस्य सकारस्य मूर्धन्यादेशः, तर्हि शास्त्ररक्षणमपि अस्ति, पुनः अस्माकं प्रेजेंटेशन् इतोपि उत्तमं भवति। सम्यक्? तथा करिष्यन्ति खलु? आम् महोदय। यतोहि यथा सूत्रेण आदिष्टं भवति तदेव आदेश प्रत्ययो इत्यस्य अर्थ स्पष्टीकृतम् एकवारं। किमिति? आदेश प्रत्ययो इति सूत्रस्य केन स्पष्टीकृतम्? अस्तु, अत्र इत्युक्ते इणुकुभ्यां, तस्य अर्थः अस्ति इणुकुभ्यां परस्य आदेशस्य, आदेशभूतस्य सकारस्य अथवा प्रत्ययावयवस्य सकारस्य मूर्धन्यादेशः भवति। इण् प्रत्याहारस्थः कश्चन वर्णः अस्ति अथवा कवर्गस्थः कश्चन वर्णः अस्ति, ततः परे यदि प्रत्ययावयवः सकारः अस्ति तस्यापि मूर्धन्यादेशः भवति, पुनः आदेशरूपः सकारः अस्ति चेत् तस्यापि मूर्धन्यादेशः भवति। सम्यक् अस्ति? अस्तु, अन्यत् सर्वम् उत्तमम् आसीत्। बहु उत्तमरीत्या एतत् प्रतिसूत्रं तत्र लेखनं सम्यक् आसीत्। शार्ट् कृत्वा पुनः उत्तमरीत्या सर्वं लिखितं, शास्त्रीयं लिखितं, वर्धापनम्। अस्तु, इदानीम् अग्रिमं प्रेजेंटेशन् स्वीकुर्मः। आम्, स्वागतम्। सागर भ्राता सन्ति? सागर्जी इदानीं दृष्टवन्तः? आमां कर्तुं शक्नुवन्ति? आम्। अस्तु, अहं भवतः प्रेजेंट् करोमि। सम्यक्? आम्। पुनः किञ्चित् स्वीयं परिचयं वदन्तु, ततः परम् एतत् करणीयं। सम्यक्? मम नाम सागर बेरा। अहं कलिकातानगरस्थिते रवीन्द्रभारती विश्वविद्यालये विशिष्ट आचार्यवर्गे पठामि। इतः पूर्वं रवीन्द्रभारती विश्वविद्यालयात् एव अहम् आचार्यवर्गस्य पाठं समाप्तिं कृतवान्। दृश्यते एतत्? आं महोदय। अस्तु, क्षणम्। कर्तुं शक्नुवन्ति इदानीम्? आम्। अहं प्रथमे सीमा शब्दस्य रूपं वदामि। मम कृते शब्दद्वयं स्थितवान् रूपसाधनाय। तत् शब्दद्वयं यथा सीमा अपि तु क्रष्टुशब्दः, एतद्द्वयं शब्दम् अस्ति मम कृते। प्रथमे अहं सीमा शब्दस्य रूपं वदामि। सीमा शब्दः सर्वादिगणे पठितः भवति, तस्मात् सर्वादीनि सर्वनामानि इति सूत्रेण तस्य सर्वनामसंज्ञा भवति। यतः हि सीमा शब्दः अकारान्त, तस्मात् तस्य स्त्रीत्वविवक्षायाम् अजाद्यता स्टाप् इति सूत्रेण टाप् प्रत्ययः भवति। अनन्तरम् अनुबन्धलोपे
सवर्ण दीर्घैकादेशे सीमा इति शब्द निष्पद्यते। ततः ज्ञाप प्रातिपदिकात् इति सूत्रेण प्रातिपदिक संज्ञायां प्रत्यय परस्य इति अधिकार बलेन स्वादि स्वजस अमट सस् इति सूत्रेण स्वादि प्रत्यये कृते सीमा प्रथमा एकवचने प्रथमायाः एकवचन विवक्षायां सीमा सु इति जाते सति सु इत्यस्य अनुबन्धलोपे अप्रिक्त संज्ञायां हल ज्ञाभ्यो दीर्घात् श्रुतिस्य अप्रिक्तं हल इत्यनेन अप्रिक्त हलः स इत्यस्य लोपे सीमा इति पदं निष्पद्यते। ततः प्रथमया द्विवचने ज्ञाप प्रातिपदिकात् इत्यनेन प्रातिपदिक संज्ञायां प्रत्ययः परश्च इत्यनेन इति अधिकार सूत्र बलेन स्वजस अमट सस् इति सूत्रेण प्रथमा द्विवचने ओ प्रत्यय कृते सीमा ओ इति रूपं निष्पद्यते। ततः परं प्रथमयो पूर्वसवर्णः इत्यनेन पूर्वसवर्ण दीर्घैकादेशे प्राप्ते दीर्घात् जसि च इति सूत्रेण तस्य बाधः भवति। पुनः वृद्धि रेचि इति सूत्रेण वृद्धि रेकादेशः प्राप्यते। पुनः ओङ्ग आपः इत्यनेन तस्यापि बाधः भवति। तदनन्तरं ओङ्ग आपः इति सूत्रेण ओकारस्थने सि इति आदेशे अनुबन्धलोपे आद्गुणः सीमे इति पदं निष्पद्यते। ततः परं प्रथम बहुवचने पूर्ववदेव प्रातिपदिक संज्ञायां प्रत्यय परश्च इति अधिक सूत्रद्वयोः अधिकार बलेन अपि तु स्वजस अमोट सस् टाभेम्भिस् इत्यनेन जस् प्रत्यये कृते अनुबन्धलोपे सीमा अस् इति रूपं निष्पद्यते। तद् अनन्तरं प्रथमयः पूर्वसवर्णः इत्यनेन पूर्वसवर्ण दीर्घैकादेशे प्राप्ते दीर्घात् जसि च इति सूत्रेण तस्य बाधः भवति। पुनः अकसवर्ण दीर्घ इत्यनेन सवर्ण दीर्घे रुत्तविसर्गे सीमा इति रूपं निष्पद्यते अर्थात् इति पदं निष्पद्यते। द्वितीय एकवचनं पूर्ववदेव प्रातिपदिक संज्ञायां प्रत्यय परश्च इति सूत्रद्वयस्य अधिकारबलेन अपि तु स्वजस अम् अट् सस् इति सूत्रेण द्वितीय एकवचने अम् प्रत्यये कृते सीमा अम् इति रूपं निष्पद्यते। तद् अनन्तरम् अकः सवर्ण दीर्घ इत्यनेन सवर्ण दीर्घ एकादेशे प्राप्ते प्रथमयः पूर्वसवर्ण इत्यनेन तस्य बाधः पुनः अमि पूर्वः इत्यनेन तस्यापि बाधः भवति। अपि तु पूर्वरूपैकादेशे सीमम् इति पदं निष्पद्यते। द्वितीयद्विवचनं प्रथमद्विवचनवदेव तत्र पूर्ववत् प्रातिपदिकसंज्ञायां प्रत्यय परश्च इति सूत्रद्वयस्य अधिकारबलेन स्वजस् अमोट् सस् इति सूत्रेण ओट् प्रत्यये कृते सीमा अनुबन्धलोपे सीमा ओ इति जाते सति प्रथमयः पूर्वसवर्णः इत्यनेन पूर्वसवर्ण दीर्घैकादेशे प्राप्ते दीर्घात् जसि च इति सूत्रेण तस्य बाधा भवति। पुनः वृद्धि रेचि इति सूत्रेण वृद्धिरेकादेशः प्राप्यते। पुनः ओङ्ग आपः इति इत्यनेन तस्यापि बाधा भवति। तद् अनन्तरम् ओङ्ग आपः इति सूत्रेण ओकारस्य स्थाने सि इति आदेशे अनुबन्धलोपे आद्गुणः इति गुणे सीमे इति पदं निष्पद्यते। द्वितीय बहुवचनं महोदय प्रातिपदिकसंज्ञः वदामि पुनः पुनः प्रातिपदिकसंज्ञा इति वदामि नो चेत् न वा
न साक्षात् रूपं सम्यगस्ति, यत् कार्यं भवति तद् वदन्तु। आम् तर्हि सीमा शब्दात् प्रातिपदिकसंज्ञायां प्रत्ययः परस्य इति सूत्रद्वयस्य अधिकारबलेन अपि तु स्व जस् अमट् सस् इति सूत्रेण द्वितीया बहुवचने सस् प्रत्यय कृते अनुबन्धलोपे सीमा अस् इति रूपं निष्पद्यते। तद् अनन्तरम् अकः सवर्णे दीर्घः इत्यनेन सवर्णदीर्घैकादेशे प्राप्ते प्रथमयः पूर्वसवर्णः इत्यनेन तस्य बाधा भवति। अपि तु पूर्वसवर्णदीर्घैकादेशे रुक्तविसर्गे सीमः इति पदं निष्पद्यते। तृतीय ततः परं तृतीय एकवचनं पूर्ववदेव प्रातिपदिकसंज्ञायां प्रत्ययः परश्च इति सूत्रद्वयस्य अधिकारबलेन स्वजस् अमट् सस् इति सूत्रेण सीमा शब्दात् तृतीय एकवचने टा प्रत्यय कृते अनुबन्धलोपे सीमा आ इति रूपं निष्पद्यते। तद् अनन्तरम् अकः सवर्णे दीर्घ इत्यनेन दीर्घ सवर्ण दीर्घैकादेशे प्राप्ते आङ्गी चापः इति सूत्रेण तस्य बाधा भवति। अपि तु अनेन सूत्रेण आकारपरे आबन्तस्य अङ्गस्य एकारः भवति। ततः परम् एचो अयवायवः इत्यनेन अयादेशे सीमया इति पदं निष्पद्यते। पुनः द्वितीय द्विवचनम् अर्थवद् अधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण सीमा शब्दस्य प्रातिपदिकसंज्ञायां प्रत्ययः परश्च इति सूत्रद्वयस्य अधिकारबलेन स्वजस् अमट् सस् इति सूत्रेण तृतीय द्विवचने भैम् प्रत्यये कृते सीमा भैम् इति रूपं निष्पद्यते। तद् अनन्तरं वर्णसम्मेलनेन सीमा भैम् इति पदं निष्पद्यते। तृतीय बहुवचनं सीमा शब्दात् तृतीय सीमा शब्दात् अर्थवद् अधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिकसंज्ञायां प्रत्ययः परश्च इति सूत्रद्वयस्य अधिकारबलेन स्वजस् अमट् सस् टाभ्यस् इति सूत्रेण भीस् प्रत्यये कृते सीमा भीस् इति रूपं निष्पद्यते। तद् अनन्तरं वर्णसम्मेलनेन रुक्तविसर्गे सीमा भी इति पदं निष्पद्यते। चतुर्थी एकवचनम् अत्रापि प्रातिपदिकसंज्ञायां प्रत्यय परश्च इति सूत्रद्वयस्य अधिकारबलेन स्वजस् अमट् सस् टाभ्यां भीस् ङे भ्यं भस् इति सूत्रेण चतुर्थी एकवचने ङे प्रत्यये कृते सीमा ङे इति रूपं निष्पद्यते। तदनन्तरम् अनुबन्धलोपे सर्वनाम्नः षड् ह्रस्वश्च इति सूत्रेण षड् आगमे तस्यापि अनुबन्धलोपे वृद्धि रेचि इत्यनेन वृद्धिरेकादेशे प्राप्ते वृद्धिरेकादेशे आपश्च ह्रस्वे सीमस्यै इति पदं निष्पद्यते। चतुर्थी द्विवचनं तृतीय द्विवचनवत् एव सीमाभ्याम् इति रूपं भवति। अत्रापि प्रातिपदिकसंज्ञा प्रत्यय परश्च इति सूत्रद्वयस्य अधिकारबलेन अपि तु स्वजस् अमट् सस् टाभ्यां भीस् ङे भ्यं भस् इति सूत्रेण भ्यां प्रत्यये कृते पुनः वर्णसम्मेलनेन सीमाभ्याम् इति रूपं निष्पद्यते इति पदं निष्पद्यते। चतुर्थी बहुवचनं सीमा अत्रापि अर्थवद् अधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिकसंज्ञायां प्रत्ययः परश्च ङ प्रातिपदिकात्
प्रत्ययः परश्च इति सूत्रत्रयस्य अधिकरणबलेन पुनः स्वजस् अमट्सष्टाभ्यां भीस् इति सूत्रेण भ्यस् प्रत्यये कृते पुनः सीमा भ्यस् इति रूपं निष्पद्यते। ततः परं वर्णसम्मेलने ऋत्वविसर्गे सीमाभ्यः इति पदं निष्पद्यते। पंचमी एकवचनम्। अत्रापि सीमा शब्दस्य अर्थवद् अधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिकसंज्ञायां ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सूत्रत्रयस्य अधिकरणबलेन अपि च स्वजस् अमट् सस् इति सूत्रेण ङसि प्रत्यये कृते अपि तु अनुबन्धलोपे सीमा अस् इति रूपं निष्पद्यते। तद् अनन्तरं सर्वनाम्नः षड् ह्रस्वश्च इति सूत्रेण आबन्तात् सर्वनाम्नः ङितां षड् आगमः आबन्तस्य ह्रस्वः भवति। ततः सीमस्य अस् इति रूपं निष्पद्यते। अकः सवर्णे दीर्घ इति सूत्रेण सवर्ण दीर्घ एकादेशे ऋत्वविसर्गे सीमस्याः इति पदं निष्पद्यते। पंचमी द्विवचनम्। अत्रापि तृतीया द्विवचनवदेव। अत्रापि कृत् अर्थवद् अधातुरप्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिकसंज्ञायां ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सूत्रत्रयस्य अधिकरणबलेन स्वजस् अमट् सस् टाभ्यां भीस् ज्ञेभं भस् भ्यस् ङसि भ्यं भस् इति सूत्रेण भ्यां प्रत्यये कृते सीमा भ्याम् इति रूपं निष्पद्यते। ततः परं वर्णसम्मेलनेन सीमाभ्याम् इति पदं निष्पद्यते। पंचमी बहुवचनं चतुर्थी बहुवचनवदेव। पंचमी बहुवचनं तत्रापि प्रातिपदिकसंज्ञायां ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सूत्रत्रयस्य अधिकरणबलेन स्वजस् अमट् सस् इति सूत्रेण भ्यस् प्रत्यये कृते सीमा भ्यस् इति रूपं निष्पद्यते। ततः परं वर्णसम्मेलनेन ऋत्वविसर्गे सीमाभ्यः इति पदं निष्पद्यते। तदनन्तरं षष्ठी एकवचनम्। पंचमी एकवचनवद् एव अत्रापि रूपं भवति। अत्र पूर्ववदेव प्रातिपदिकसंज्ञायां प्रत्ययः परश्च इति सूत्रत्रयस्य अधिकरणबलेन स्वजस् अमट् सस् इति सूत्रेण ङस् प्रत्यये कृते सीमा अनुबन्धलोपे सीमा अस् इति रूपं निष्पद्यते। तद् अनन्तरं सर्वनाम्नः षड् ह्रस्वश्च इत्यनेन आबन्तात् सर्वनाम्नः ङितः षडागमः आबन्तस्य ह्रस्वः भवति। पुनः आबन्तस्य ह्रस्वः भवति। ततः सीमस्य अस् इति रूपं निष्पद्यते। अकसवर्णदीर्घः इति सूत्रेण सवर्णदीर्घ एकादेशे ऋत्वविसर्गे सीमस्य इति रूपं निष्पद्यते। तदनन्तरं षष्ठी द्विवचनम्। पूर्ववदेव प्रातिपदिकसंज्ञायां ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सूत्रत्रयस्य अधिकरणबलेन स्वजस् अमट् सस् इति सूत्रेण षष्ठी द्विवचने सीमा शब्दात् उस् प्रत्यये कृते सीमा उस् इति रूपं निष्पद्यते। तद् अनन्तरम् आङि चापः इत्यनेन इति सूत्रेण ओसि परे आबन्तस्य अङ्गस्य एकारादेशे एचो अयवायावः इति सूत्रेण अयादेशे ऋत्वविसर्गे सीमयः इति पदं निष्पद्यते।
तदनन्तरं षष्ठी बहुवचनम् अत्रापि प्रातिपदिकसंज्ञायां ज्ञप्रातिपदिकात् प्रत्ययः परश्च इति सूत्रत्रयस्य अधिकरबलेन सो यस् अमोट् सस् टाभ्यामिस् इति सूत्रेण आम् प्रत्यये कृते सीमा आम् इति रूपं निष्पद्यते तद् अनन्तरम् आमि सर्वनाम्नः सुट् इति सूत्रेण यतः हि अत्र सर्वनामसंज्ञा अस्ति ततः आमि सर्वनाम्नः सुट् इति सूत्रेण सुडागमे अनुबन्धलोपे सर्वासाम् इति पदं निष्पद्यते तदनन्तरं सप्तमी एकवचनम् अत्रापि प्रातिपदिकसंज्ञायां ज्ञप्रातिपदिकात् प्रत्ययः परश्च इति सूत्रत्रयस्य अधिकारबलेन सुअजस् अमोट् सस् इति सूत्रेण निप्रत्यये कृते ङे राम नद्यां निभ इति सूत्रेण आवन्तात् परस्य ङे आमादेशे ङे आमादेशे सर्वनाम्नः षड् ह्रस्वश्च इति सूत्रेण षडागमे आवन्तस्य ह्रस्वे अकः सवर्णे दीर्घ इति सूत्रेण दीर्घे सर्वस्याम् इति पदं निष्पद्यते तदनन्तरं सप्तमी द्विवचनं षष्ठी द्विवचनवदेव अत्रापि प्रातिपदिकसंज्ञायां प्रत्ययः पर ज्ञप्रातिपदिकात् प्रत्ययः परश्च इति एकं सूत्रत्रयस्य क्षणं अधिकार सागर जी आम्। सीमा शब्दः अस्ति खलु आम्। सीमा शब्दः पुनः सर्वा इति परिवर्तितम् अस्ति आम् आम् महोदय आम् तत् परिवर्त्य वदन्तु चिन्ता नास्ति आम् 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 अत्रापि सीमा शब्दात् सप्तमी द्विवचने ओस् प्रत्यये कृते सीमा ओस् इति रूपं निष्पद्यते तद् अनन्तरम् आङि चापः इत्यनेन ओसि प्रत्यये परे आवन्तस्य अङ्गस्य एकारादेशे एचोऽयवायावः इति सूत्रेण अयादेशे ऋत्वविसर्गे सीमयः इति पदं निष्पद्यते तदनन्तरं सप्तमी बहुवचनं सीमासु इति रूपं निष्पद्यते अत्र सीमा शब्दात् सीमा शब्दस्य प्रातिपदिकसंज्ञायां ज्ञप्रातिपदिकात् प्रत्ययः परश्च इति सूत्रत्रयस्य अधिकारबलेन स्वजस् अमोट् सस् इति सूत्रेण सुप्रत्यये कृते सीमा सुप् इति रूपं निष्पद्यते तदनन्तरं सुप् इत्यस्य अनुबन्धलोपे पुनः वर्णसम्मेलने सम्मेलने सीमासु इति रूपं निष्पद्यते इति पदं निष्पद्यते तदनन्तरं संबोधन एकवचनम् अत्रापि सीमा शब्दस्य अर्थवद् अधातुर अप्रत्ययः प्रातिपदिकमिति सूत्रेण प्रातिपदिकसंज्ञायां ज्ञप्रातिपदिकात् प्रत्ययः परश्च इति सूत्रत्रयस्य अधिकारबलेन पुनः स्वजस् अमोट् सस् इति सूत्रेण संबोधनस्य प्रथमयः एकवचने संबोधनस्य एकवचने सुप्रत्यये कृते सीमा सु इति रूपं निष्पद्यते पुनः एकवचनं सम्बुद्धि इति सूत्रेण संबोधनस्य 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 एकवचनस्य सम्बुद्धिसंज्ञायां सम्बुद्धौ च इति सूत्रेण सम्बुद्धौ परे आवन्तस्य अङ्गस्य एकारे एङ् ह्रस्वात् सम्बुद्धे इत्यनेन एङन्तात् परस्य सम्बुद्धे सकारलोपे हे सर्वे इति पदं निष्पद्यते तद् अनन्तरं संबोधन द्विवचनं प्रथमा द्विवचनवत् एव रूपं भवति अत्र सीमा शब्दात् प्रथम एकवचने सुप्रत्यये कृते सीमा सु इति रूपं निष्पद्यते
तद् अनन्तरं सु इत्यस्य अनुबन्धलोपे अप्रिक्तसंज्ञायां हल् ङ्याभ्यो दीर्घात् सुतिस्य अप्रिक्तं हल् इत्यनेन अप्रिक्तहलः स इत्यस्य लोपे सीमा इति पदं निष्पद्यते। पुनः संबोधनस्य बहुवचनं अत्रापि प्रथमा बहुवचनवदेव रूपं नहि अहम् अत्र एका त्रुटि कृता। प्रथम एकवचनस्य रूपम् अत्र उक्तं मया। आं वदतु। संबोधनस्य संबोधनस्य द्विवचने सीमा शब्दात् ओ प्रत्यये कृते प्रथमयः पूर्वसवर्णः इत्यनेन पूर्वसवर्ण दीर्घ एकादेशे प्राप्ते दीर्घात् जसि च इति सूत्रेण तस्य बाधः भवति। पुनः वृद्धिरेचि इति सूत्रेण वृद्धिरेकादेशः प्राप्यते। पुनः ओङ् आपः इत्यनेन तस्यापि बाधः भवति। तद् अनन्तरम् ओङ् आप इति सूत्रेण ओकारस्य स्थाने सि इति आदेशे अनुबन्धलोपे आद् गुणः इति गुणे सीमे इति पदं निष्पद्यते। तदनन्तरं संबोधनस्य बहुवचनम् अत्रापि प्रथमा बहुवचनवद् एव रूपं भवति। अत्रापि सीमा शब्दात् जस् प्रत्यये कृते अनुबन्धलोपे सीमा अस् इति रूपं निष्पद्यते। तद् अनन्तरं प्रथमयः पूर्वसवर्णः इत्यनेन पूर्वसवर्ण दीर्घ एकादेशे प्राप्ते दीर्घात् जसि च इति सूत्रेण तस्य बाधः भवति। अपि तु अकः सवर्णे दीर्घ इत्यनेन सवर्ण दीर्घे रुत्तविसर्गे सीमा इति रूपं निष्पद्यते। आं महोदय। सम्यक् अस्ति, बहु उत्तमं। सीमा शब्दस्य रूपम् अस्माभिः दृष्टम्। अत्र परिष्कारांशाः वक्तव्याः। भवद्भिः सर्वैः अपि श्रुतं। कश्चन परिष्कारः अस्ति? महोदय श्रूयते ध्वनिः आगच्छति? आम्, आगच्छति, वदन्तु। अस्तु। यदा सर्वादौ यदा सर्वशब्दस्य सर्वादिगणे पाठः अस्ति अतः तस्य सर्वनामसंज्ञा अस्ति। परन्तु अत्र सीमशब्दस्य पाठः अस्ति, तर्हि सीमशब्दस्य सर्वादिगणे पाठः अस्ति अतः सर्वनामसंज्ञा अस्ति। परन्तु सीमा इति शब्दस्य पाठः नास्ति, तर्हि तस्य कथं भवति इति प्रश्नः आगच्छति। अतः तस्य उल्लेखं करणीयम्। अत्र एकं वार्तिकम् अस्ति, प्रथमलिङ्गग्रहणं च इत्यस्य तत्र उल्लेखः करणीयः। प्रथमलिङ्गग्रहणं च इत्यस्य उपयोगः भविष्यति अथवा प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम्? आमां, प्रातिपदिकग्रहणलिङ्गविशिष्टस्यापि ग्रहणम्। आमां, तदेव। अस्तु, तर्हि तस्य उल्लेखः करणीयः। अस्तु, आदौ एव एकवारम् उल्लेखं कुर्वन्ति चेत् सम्यक् भवति। बहु उत्तमं गदाधर जी। अन्यः कश्चन परिष्कारः? इतोपि एकं वदामि। आं, वदन्तु। यदा प्रथमा द्विवचने इतोपि द्वितीया द्विवचने षि इति आदेशः भवति, तदा यदा अनुबन्धलोपं कुर्मः तदा एतस्य अपि उल्लेखः करणीयः अतिदेशसूत्रस्य स्थानिवत् आदेशः अनलविधौ। यतोहि साक्षात् अनुबन्धं कर्तुं न शक्नुमः तत्र। पुनः एकवारं वदन्ति वा? आम्, यदा प्रथमा द्विवचने द्वितीया द्विवचने च यदा सि आदेशः भवति ओकारस्य, तदा वयं शकारस्य साक्षात् अनुबन्धं कर्तुं न शक्नुमः। तत्र स्थानिवत् आदेशः अनलविधौ इति सूत्रस्य सहायता अपेक्षते। तस्यापि उल्लेखः करणीयः। सकारस्य अनुबन्धः? हा, लशक्वतद्धिते इति सूत्रेण वयम् अनुबन्धं कुर्मः, तर्हि तत्र प्रत्ययत्वम् अपेक्षितं खलु। प्रत्ययत्वं षि इति तु प्रत्ययः नास्ति। आम्, सत्यं। तर्हि एतद् अस्ति, औङ्गः षि इति अस्ति खलु। इत्युक्ते औङ् आपः इत्यनेन औकारः औङ्गस्य स्थाने औकारविभक्तेः षि आदेशः क्रियते। सम्यक्। तर्हि शकारलोपः अपेक्षितः इदानीम् अस्माभिः। अस्तु, लशक्वतद्धिते प्रत्ययादौ लशकवर्गाः इताः स्युः, अयमस्ति तस्य अर्थः। अस्तु, तर्हि तस्मिन् षि यः आदेशः जातः तस्मिन् प्रत्ययत्वम् अपेक्षितम् अस्ति। अस्तु, एतस्मात् कारणात् तत्र अस्माभिः स्थानिवदादेशो अनल्विधौ इत्यस्य उल्लेखः करणीयः। इत्युक्ते प्रत्ययस्य स्थाने आदेशः जातः चेत् तस्मिन् प्रत्ययत्वम् आगच्छति। अयम् उल्लेखः अपेक्षितः। बहु उत्तमम्। अन्यः कश्चन परिष्कारः? अस्तु, सम्यक् आसीत्। तर्हि आहत्य बहु उत्तमम् आसीत्।
पुनः इत्युक्ते सीमाशब्दस्य रूपाणि वयम् अत्र न साधितवन्तः, अत्रैव साक्षात् दृष्टवन्तः। यद्यपि समानं रूपम् अस्ति तथापि तत्र प्रक्रिया अस्माभिः दृष्टा। एकः मातृशब्दः ऋकारान्तः शब्दः स्त्रीलिङ्गः अस्माभिः दृष्टः, पुनः सर्वनामशब्दः सीमाशब्दः स्त्रीलिङ्गे कथं प्रयुज्यते इति अस्माभिः दृष्टः। उत्तमम् आसीत्, बहु उत्तमः आयासः, एवम् एव अस्माभिः प्रयासः करणीयः। पुनः अद्य मन्ये समयः जातः अस्ति, एतस्मात् कारणात् अग्रिमं प्रेजेण्टेशन् न स्वीकुर्मः। यद्यपि अग्रिमः शब्दः अपि प्रायः सागरभ्रात्रा साधितम् आसीत्, किन्तु तन्न स्वीकुर्मः, तत् कस्मिंश्चित् अन्यस्मिन् दिवसे वयं स्वीकरिष्यामः। अस्तु, सम्यक् अस्ति? आम् महोदय। आम्। पुनः केचन प्रश्नाः पृष्टाः आसन्, तस्य उत्तराणि वदामि, ततः परं विरमामः। अस्तु, एतत् विभा भगिनी अस्ति अद्य? विभा भगिनी अस्मि। अस्ति खलु? आह इति शब्दः पृष्टः आसीत्, आह इति धातुरूपं पृष्टवत्यः। अस्तु, तत् ब्रूय धातोः एव अस्ति। ब्रूय धातोः लट् लकारस्य प्रथम एकवचनस्यैव रूपम् अस्ति। तत्र यद्यपि ब्रवीति इत्यपि रूपं भवति, आह इत्यपि रूपं भवति। अस्तु, तत्र इत्युक्ते णलादि आदेशविधायकं विकल्पेन णलादि आदेशविधायकम् एकं सूत्रमस्ति, तत् पश्यन्ति चेत् स्पष्टं भवति। ब्रुवः पञ्चानाम् आदित आहो ब्रुवः, आह आदेशविधायकम् एतदेव सूत्रं भवति ब्रूय धातोः। सम्यक् अस्ति? पुनः आह भवति, वदन्तु। सूत्रम् एकवारं पुनः वदतु महोदय। आम्, एतदहम् अत्र लिखामि। ब्रुवः पञ्चानाम्, ब्रुवः पञ्चानाम् आदित आहो ब्रुवः, आदित आहो ब्रुवः। प्रेजेण्टिङ्ग् समापनीयम्। अस्तु, तज्जायमानमस्ति का? अस्तु, सम्यक्। आहो ब्रुवः, धन्यवादः। ब्रुवः एतत् सूत्रमस्ति, आह आदेशविधायकम्। अस्तु, पुनः लट् लकारेपि णलादयः प्रत्ययाः भवन्ति ब्रूय धातोः। सम्यक्, पुनः तस्य आह आदेशः तदानीमेव क्रियते। अतः आह, आहतुः, आहुः इत्येवमपि रूपाणि चलन्ति, पुनः ब्रवीति इत्येवमपि रूपाणि अस्माभिः दृश्यन्ते। सम्यक् अस्ति? सम्यक् अस्ति विभा भगिनी? एतत् धन्यवादः महोदय। अस्तु, आं वदन्तु, वदन्तु संध्या। आह, आहतुः, आहुः, ये लट लकार के रूप होंगे या ऐसे ही परोक्ष भूतकाल के भी रूप ऐसे ही चलते हैं? अतुः, उहु। किन्तु लट् लकारे एवमेव रूपम् अस्ति। तत्र एतत् सूत्रम् अस्ति खलु, एतेन उच्यते परस्मैपदानां। लट् लकारे परस्मैपदे पञ्चानाम्, आदित पञ्चानां, तिप्तश्चि सिप्थस् एतेषां पञ्चानां स्थाने णलादयः आदेशाः विकल्पेन भवन्ति, पुनः ब्रूय धातोः आह आदेशश्च भवति तदानीम्। अस्तु, एतत् सूत्रम् एकवारं पश्यन्ति चेत् स्पष्टं भवति। अस्तु, सम्यक् अस्ति। पुनः एतद् आसीत्, एतत् ऐगिरिनन्दिनी, एतत् पृष्टमासीत् खलु? तत्र ऐ इति वर्तते, सम्बोधनम् एव अस्ति। अयं शब्दः अस्ति खलु तत्र, ऐ इति। ऐ एवम् उच्यते खलु, ऐ भो मान्याः, एवं वयं प्रयोगं कुर्मः खलु बहुधा, शृणुमः। एतत् सम्बोधनम् एव अस्ति। अस्तु, ऐ गिरिनन्दिनी, हे गिरिनन्दिनी, अयमेव अभिप्रायः। सम्बोधयामः वयं। हे परतया ऐ इति सम्बोधनम्। हा, ऐ इति सम्बोधनम् अस्ति, ऐ। अस्तु, अम्बा इति नास्ति तदा। किमिति? अम्बा इति नास्ति, अम्बा अर्थः नास्ति, न सम्बोधनम् अस्ति अर्थः। पुनः अन्यानि विशेषणानि सन्ति तत्र श्लोके, तद्वयं द्रष्टुं शक्नुमः। अस्तु, पुनः सर्वशः इति पृष्टः आसीत् कदाचित्। सर्वशः इति अव्ययपदमस्ति। सर्वशः, गायत्री भगिनी अस्ति? सर्वशः एतत् अव्ययपदमस्ति। अस्तु, एतद् अव्ययपदमस्ति, यथावत् प्रयुज्यते, अस्य रूपपरिवर्तनं न भवति।
किन्तु अस्य पुनः एतत् सर्वतः प्रकारेण सर्वप्रकारेण इति अस्य अर्थः भवति। अस्तु, अस्मिन् अर्थे एतत् अव्ययपदं प्रयुज्यते। सम्यक् अस्ति? आं महोदय। अस्तु, एते प्रश्नाः आसन् केचन। पुनः अत्र आं वदन्तु सरोजि। सिद्धान्तकौमुद्याः कारकप्रकरणस्य एकं प्रश्नमस्ति, पृच्छामि वा? अस्तु, पृच्छन्तु, प्रयासं करोमि, नो चेत् श्वः वदिष्यामि। आं वदन्तु। नियतोपस्थितिकः प्रातिपदिकार्थः इत्यस्य अर्थः एकवारं वदतु। नियतोपस्थितिकः प्रातिपदिकार्थः, एतस्य अयम् अभिप्रायः अस्ति यत् शब्दं श्रुत्वा यस्य नियता उपस्थितिः भवति, सर्वदैव उपस्थितः भवति यः कश्चन अपि शब्दः उच्चरितः, तत्र तस्य उपस्थितिः अनिवार्या, स एव उच्यते नियतोपस्थितिकः। नियता इत्युक्ते सर्वदैव स्थिता उपस्थितिः यस्य भवति, अनिवार्यतया यस्य उपस्थितिः भवति। तर्हि यदा कदापि वयं शब्दं शृणुमः तदा काचित् जातिः भवति, कश्चन व्यक्तिः उपस्थितः भवति। पुनः लिङ्गम् इत्युक्ते अनन्तरम् उपस्थितं भवति इति अभिप्रायः अस्ति, अतः जातिव्यक्ति इति गृह्यते। अस्तु, नियतोपस्थितिकशब्दात्। पुनः लिङ्गाधिक्ये तैः प्रातिपदिकार्थलिङ्गपरिमाणे अत्र लिङ्गग्रहणं कृतं चेत् नियतोपस्थितिके एते लिङ्गग्रहणं न कुर्वन्ति, जातिग्रहणं पुनः व्यक्तिग्रहणं कुर्वन्ति। अस्तु, इत्युक्ते यस्य अनिवार्यतया उपस्थितिः अस्ति स एव उच्यते नियतोपस्थितिकः। सम्यक्? आं महोदय। सम्यक् महोदय, अस्ति? आं वदन्तु गदाधर्जी। तत् वृधातोः आह इति रूपं केन सूत्रेण भवति वामभागे किञ्चित् लिखन्तु, यतोहि प्रकाशः अधिकः अस्ति मध्यभागे, अतः लेखितुं न शक्यते। आम्, ब्रुवः पञ्चानाम् आदित आहो ब्रुवः, एतत् सूत्रमस्ति। इदानीं दृश्यते, एकवारं वदन्ति चेत्। क्षणमेकम्, अथवा अहं चैट बॉक्स भगिनी, लैपटॉप एंगल अगर आप चेंज कर देंगे, किमिति? आपके लेफ्ट में लैपटॉप का एंगल चेंज कर देंगे तो शायद वो दिखेगा। सामने बहुत प्रकाश है लाइट का। महोदय, चैट् मध्ये लिखितुं शक्नोति। मोर ब्राइटर। अहं चैट बॉक्स मध्ये लिखामि, चिन्ता नास्ति। अस्तु, अत्रैव लिखामि, स्पष्टं भवति। भगिनी, क्षणमेकम्। आं वदन्तु। हा, अयि शब्दः इदानीं तस्य सम्बोधनं केवलं स्त्रीलिङ्गे एव इति अस्ति वा, अथवा सर्वत्र पुल्लिङ्गे? सम्बोधनस्य कृते कर्तुम् अयि भो मान्याः, तत्रापि अयि इति प्रयुज्यते खलु अस्माभिः। अस्तु, तथा अस्ति, अयि इति सार्वत्रिकः अस्ति। ओहो, अत्र एतत् हिन्दी नास्ति, मम लैपटॉप मध्ये हिन्दी नास्ति। क्षणमेकम्। महोदय, वामभागे लिखन्तु, चिन्ता नास्ति, वामभागे लिखन्तु। आम्, अत्र लिखामि, अत्र दृश्यते? न न न, वामभागे। अस्तु, अपोजिट्। अत्र दृश्यते? इदानीं सम्यक्, आं सम्यक् अस्ति। अस्तु, ब्रुवः पञ्चानाम् आदित आहो ब्रुवः। सम्यक् अस्ति? आम्। एतत् सर्वम् अस्माकं किम् अस्ति, एतत् षड्लिङ्गं समाप्तं भवति चेत् ततः परम् अव्ययप्रकरणम् अस्ति प्रायः, ततः परं किञ्चिदिव अग्रे एतत् तिङन्तम् आरभते, तद् वयं पठिष्यामश्चेत् अस्माकं सर्वं स्पष्टं भविष्यति। सम्यक् अस्ति? महोदय, एकः भिन्नः प्रश्नः अस्ति सन्धिप्रकरणविषये। यदा सन्धि भवति भविष्यति तदा किम् अर्धमात्राकालिक उच्चारणकालस्यैव व्यवधानं भवति न वा तस्य न्यूनमपि? किमिति पुनः वदन्तु। द्वयोर्वर्णयोः यदा व्यवधानं भवति सन्धिविषये, तदा किम् अर्धमात्रिक उच्चारणकालस्यैव व्यवधानं भवति न वा तस्यापि न्यूनं? नै, ततः न्यूनं न शक्यत एव। तत् इत्युक्ते तावद् व्यवधानं तु भवत्येव, अतः अर्धमात्राकालव्यवायातिरिक्तव्यवाये एवं सन्धिकार्यं भवति। अस्तु, अर्धमात्राकालस्य व्यवधानम् अस्ति चेत् भवत्येव। अस्तु,
अस्तु तर्हि महोदय आं वदन्तु। एतद् विषयं मम समीपे स्पष्टं न भवति। किमिति? कृपया एषः विषयः स्पष्टः न भवति मम समीपे। अस्तु किञ्चन एतत् यथा यद्यपि इति शब्दः अस्ति खलु, यदि अपि, आम् यदि इति वदामः पुनः अपि इति वदामः, तत्र व्यवधानं जातं। पुनः यद्यपि, यद्यपि अत्रापि इकार अकारयोः कश्चन भेदः अस्ति, तत्र व्यवधानं तु अस्ति एव, यतोहि तत्र वर्णद्वयम् अस्ति चेत् व्यवधानम् अस्ति एव। इत्युक्ते वचनकाले व्यवधानं भवति, तथा अस्ति। तदानीं यदि अपि, यद्यपि, यदि अपि एवं झटिति झटिति वदामः, यदा अर्धमात्राकालव्यवधानं भवति पुनः ततः पुनः सन्धिकार्यम् आरभते। अस्तु, व्यवधानम् अधिकं कुर्मः चेत् सन्धिकार्यं न भवति, तथा अस्ति। इत्युक्ते वचनकाले व्यवधानं, वचनकाले व्यवधानं, यत्किमपि सन्धिकृतं सूत्रं सन्धिकृतं शब्दं पश्यन्ति खलु, तत्र शब्दे यस्य यस्य सन्धिकार्यम् अस्ति तस्य उक्त्वा अस्माभिः उच्चारणं करणीयं। यदा अर्धमात्राकालं व्यवधानं भवति चेत् सन्धिकार्यम् अवश्यं भवत्येव, उच्चार उक्त्वा पश्यन्ति चेत्। अस्तु, आम् सम्यक् अस्ति, तदस्ति। महोदय, यदि अपि यकारः अत्र अर्धमात्राकालिक मात्रा अस्ति इति नहीं, एवं अयम् रूपेण अभिप्रायः नास्ति। यथा यदि अस्ति खलु, यदि आम् अस्ति पुनः अपि अस्ति, एवं वयं यद्यपि एतत् चिह्नं योजयामः, किन्तु एतत् चिह्नं वस्तुतः शास्त्रे तु नास्ति, एतद् वयम् अवगमाय केवलं योजयामः। सम्यक्। आम् पुनः एतस्य उच्चारणं यदा वयं कुर्मः, यदि शब्दस्य अपि शब्दस्य च, पुनः इकार अकारयोः मध्ये यदा अर्धमात्राकालव्यवधानं भवति तदानीम् एतत् सन्धिकार्यं भवति, शीघ्रम् उच्चारयन्ति चेत्। अस्तु, महोदय, अर्धमात्राकालिक कालः इत्युक्ते किं बोध्यते, अहं न अवगम्यते। अर्धमात्राकालः इत्युक्ते अर्धमात्रायाः उच्चारणे यावान् समयः अपेक्षितः भवति तावानेव समयः यदा अत्र भवति। सम्यक्। आम् यद्यपि अर्धमात्रायाः उच्चारणं न शक्यते एव, यतोहि क इत्यस्यापि उच्चारणं कुर्मः चेत् अकारः अपेक्षितः उच्चारण क क इत्युक्ते तत्रापि अकारः अस्ति एव, यद्ध्वनिः निर्गच्छति, यः ध्वनिः निर्गच्छति कण्ठात् तत् अकारसहितः एव ध्वनिः अस्ति। हलन्तस्य उच्चारणं न शक्यते एव, तथापि वयं केवलं प्रक्रियाबोधाय तथा उच्चारणं कुर्मः। अतः ककारस्य अर्धस्य हलन्तस्य यावान् उच्चारणकालः अपेक्षितः, क अ इति भवति चेत् तत्रापि क इति तु अस्ति एव हलन्तककारः, तस्यापि उच्चारणे कश्चन कालः गच्छति, यावान् कालः गच्छति स एव कालः अर्धमात्राकालः अस्ति। अस्तु, सम्यक् अस्ति। अस्तु, तर्हि अत्रैव विरमामः इदानीं। महोदय, धन्यवादः महोदय। आम्, वदन्तु। मम किञ्चित् शङ्का अस्ति सिद्धान्तकौमुद्याः। अतः वदन्तु।